गुरवे नमस्कारोमि। अद्य वयं महिला सशक्तीकरणस्य विषये कचित् वदामि। प्राचीनकालात् अस्माकं समाजे स्त्रीणां महत्त्वपूर्णस्थानं वर्तते। यत्र नार्यस्तु पूज्यन्ते रमन्ते तत्र देवताः इत्युक्ति प्रसिद्धैव अस्याः उक्ते अर्थ यत्र महिलानां समानः भवति तत्रैव सुखं समृद्धि च तिष्ठति। नारी केवलं माता, भगिनी अथवा पुत्री नास्ति, सा समाजस्य कुशलां वस्तुकारा अपि।